श्रीस्कन्द उवाच। योगीश्वरो महासेनः कार्तिकेयोऽग्निनन्दनः स्कन्दः कुमारः सेनानी स्वामी शङ्करनन्दनः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी सिकिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिन्धुः सारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मा गुणाधीश पूर्वजो मुक्तिमार्गकृत् सर्वागमप्रणेता च वाञ्छितार्थप्रदायक अष्टाविंशतिनामानि मदीयानीति यः पठेत् प्रत्युषं श्रद्धया युक्तो मुक्तो वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानि कीर्तयेत् महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा धनार्दी धनमाप्नोति ज्ञानार्दी ज्ञानमाप्नुयात् यद्यदिच्छति तत् सर्वं लभते भक्तिमान् नरः अष्टोत्तरशतावृत्त्या नियतः परिपूजयेत् सहस्रवारपाठेन मदीयोऽसौ भवेन्नरः।